अत्यन्तशक्तियुतवादश्रीदत्तात्रेय अष्टचक्रबीजस्तोत्रम् मूलाधारे वारिजपत्रे चतुरस्रं वंशं शंसं संवर्णविशाले सुविशालै रक्तं वर्णं श्रीगणनाथं भगवन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि स्वाधिष्ठाने षड्डलपत्रे तनुलिङ्गे बालां तावद्वर्णविशालै सुविशालै पीतं वर्णं वाक्पतिरूपं द्रुहिणं तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि नाभौ पद्मे पत्रदशाब्दे ढ्वर्णे लक्ष्मीकान्तं गरुडारूढं नरवीरं नीलं वर्णं निर्गुणरूपं निगमान्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि हृत्पद्मान्ते द्वादशपत्रे काठवर्णे साम्बं शैवं हंसविशेषं शमयन्तं सर्गस्थित्यन्तं कुर्वन्तं शिवशक्तिम् दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि कण्ठस्थाने चक्रविशुद्धे कमलान्ते चन्द्राकारे षोडसपत्रे स्वरवर्णे मायाधीशं बीजशिवं तं निजरूपं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि आज्ञाचक्रे भ्रुकुटिस्थाने द्विदळान्ते हं क्षं बीजं ज्ञानसमुद्रं गुरुमूर्तिं विद्युद्वर्णं ज्ञानमयं तं निटिलाक्षं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि मूर्ध्निस्थाने वारिजपत्रे शशिबीजे शुभ्रं वर्णं पद्मसहस्रं सुविशालं हं बीजाख्यं वर्णसहस्रं तुरीयान्तम् दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोस्मि ब्रह्मानन्दं ब्रह्ममुकुन्दं भगवन्तं ब्रह्मज्ञानं सत्यमनन्तं भवरूपम् पूर्णं चिद्घणपञ्चमखण्डं शिवरूपं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि शान्ताकारं शेषशयानां सुरवन्द्यम् कान्तानाथं कोमलगात्रं कमलाक्षं चिन्तारत्नं चिद्गणपूर्णं द्विजराजं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि इति श्रीमशङ्कराचार्यविरचित अजपाजपस्तोत्रम् नाम श्रीदत्तात्रेय अष्टचक्रबीजस्तोत्रम्